अशेषे हि देशे अद्यारभ्य निःशुल्करूपेण अवधानतापरं सूच्यौषधं प्रदातुं 75-दिवसीयं राष्ट्रव्यापी सूच्यौषधाभियानस्य अमृत महोत्सवः समारभते। वयसा 18तः अधिकेभ्यः सर्वेभ्यः अर्हता प्राप्त जनेभ्यः प्रदास्यते अवधानतापरं पुटकम्। केरल राज्ये मंकीपॉक्स इत्याख्य रोगस्य प्रकरणानां पुष्ट्यानन्तरं केन्द्र प्रशासनं स्थितिं सम्मुखीकर्तुं प्रेषयत् उच्चस्तरीयं दलम्। केन्द्रीय दलं स्थितिं सम्मुखीकर्तुं राज्यस्य स्वास्थ्याधिकारिणां करिष्यते सहयोगः। गुजरात महाराष्ट्र राज्ययोः अतिवृष्टिः जलौघस्य च प्रकोपः प्रवर्तते। इतरां गुजरातस्य 8 जनपदेषु अद्य अतिवृष्ट्याः भीषणसञ्चेतना प्रसारिता। महाराष्ट्रस्य चन्द्रपुरनगरस्य नैके ग्रामाः जलमग्नाः। जलौघप्रभावितक्षेत्रेषु राष्ट्रियापत्मोचनबलस्य राज्यापत्मोचनबलस्य च नैकानि दलानि साहाय्योद्धारकार्येषु प्रवर्तन्ते। श्रीलंकायां गोताबाया राजपक्षे वर्यस्य राष्ट्रपतिपदात् त्यागपत्रस्य अद्य भविष्यति औपचारिकी उद्घोषणा। संसदः अध्यक्षः स्पष्टीकृतवान् यत् विधिपरीक्षणानन्तरं भविष्यति त्यागपत्रस्य उद्घोषणा। ब्रिटेन देशस्य प्रधानमन्त्रिपदाय भारतीयमूलस्य सांसद ऋषि सुनकः इतोपि सुदृढस्थितौ। द्वितीयचरणात्मके मतदाने 100-100 मतानि अधिगम्य शीर्षस्थाने। पेनी मोर्डन्ट द्वितीये, लिज ट्रस च तृतीये स्थाने वर्तते। सोमवासरे समनुष्ठास्यते आगामि चरणात्मकं मतदानम्। अपि च क्रीडावार्तायाम् इंग्लैण्डं विरुध्य स्पर्धमानायाम् एकदिवसीय स्पर्धा श्रृंखलायां ह्यः भारतम् इंग्लैण्ड दलेन 100 धावनाङ्कैः पराजयमुखं प्राप्तवत्। तिसृणाम् एकदिवसीय स्पर्धा श्रृंखलायाम् उभे दले एकेन अङ्केन समत्वं भजेते। निर्णायिकी स्पर्धा रविवासरे क्रीडिष्यते। अभिवादये, अहमस्मि रचा। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। अथ वार्ताः विस्तरेण। शासकीयेषु कोविड सूच्यौषधाभियान केन्द्रेषु सर्वेभ्यः अर्हता प्राप्त जनेभ्यः निःशुल्कतया अवधानतापरं सूच्यौषधं प्रदातुं 75-दिवसीयः कोविड सूच्यौषधाभियानपरः अमृत महोत्सवः अद्य समारभते। विशेषाभियानस्य अस्य उद्देश्यं वयसा 18तः अधिकेभ्यः अर्हता प्राप्त जनेभ्यः कोविड रोधी सूच्यौषधस्य अवधानतापरं पुटकं प्रदातुं जवीयस्य गत्या कार्याचरणं विद्यते। केन्द्रीय स्वास्थ्य मन्त्रालयः अवोचत् यत् इदं विशेष कोविड रोधी सूच्यौषधाभियानं स्वतन्त्रतायाः अमृत महोत्सवस्य भागं विद्यते। अभियानमिदं जुलाई मासस्य 15 दिवसादारभ्य सितम्बर मासस्य 30 दिवसं यावत् 75 दिवसेषु समायोज्यते। अवधानतापरं पुटकं स्वीकर्तुं प्राप्तार्हत जनेषु वयसा 18 वर्षीयेभ्यः अधिकाः ये सर्वे जनाः सन्ति ते कोविड रोधी सूच्यौषधस्य द्वितीयपुटकं 6 मासात् पूर्वं 26 सप्ताहात् पूर्वम् अभिस्वीकृतवन्तः इति। राज्यानि केन्द्रशासितप्रदेशाश्च प्रार्थिताः सन्ति यत् ते 75 दिवसेषु प्रचाल्यमाणम् अमुं कोविड रोधी सूच्यौषधस्य अमृत महोत्सवम् एकं विशाल जनसमर्थनेन सह जनाभियान रूपेण एकेन शिविरदृष्टिकोणमाध्यमेन कार्यान्वयनं कुर्वन्तु इति। एतदतिरिच्य चतुर्धाम यात्रा, अमरनाथ यात्रा, कांवड़ यात्राभिः सहैव सर्वेषु विशेषावसरेषु जनसमूह मार्गेषु विशेष सूच्यौषधाभियान शिबिराणाम् आयोजनाय परामर्शः प्रदत्तः अस्ति। सममेव राज्याणां केन्द्रशासित प्रदेशानां सर्वेषु बृहत् शासकीयेषु वैयक्तिक कार्यालय परिसरेषु, औद्योगिक प्रतिष्ठानेषु, रेलस्थानकेषु, अन्तर्राज्यीय बसयान स्थानकेषु, विद्यालयेषु, महाविद्यालयेषु च विशेष कार्यस्थल सूच्यौषधाभियान शिबिराणां सञ्चालनं विधातुं परामर्शः प्रदत्तः अस्ति। देशे 75 दिवसीयः कोविड सूच्यौषधाभियानपरः अमृत महोत्सवः अद्य समारभते।
तत्रैव देशे अधुना यावत् कोरोना सूच्यौषध प्रदानस्य संख्या प्रायः 200 कोटि परं यावत् विवर्धते। देशे राष्ट्रव्यापी सूच्यौषध प्रदानाभियानान्तर्गतं साम्प्रतं यावत् 44,00,999,100 कोरोनारोधी सूच्यौषधानि जनेभ्यः प्रदत्तानि। ह्यः सायं 7 यावत् 32,000,16,00,000 एतानि सूच्यौषधानि जनेभ्यः प्रदत्तानि। इदं सूच्यौषधाभियानं देशे कोरोना महामार्याः जनानां सुरक्षायाः एकं महत्वपूर्णं माध्यमं वर्तते। अपि च अस्याभियानस्य उच्च स्तरे नैरन्तर्येण समीक्षा अवलोकनं च प्रचलति। भारते मंकी पॉक्स इत्येतस्य रोगस्य प्रकरणानि पुष्टिं गतानि। रोगिणः दिनत्रयपूर्वमेव संयुक्तारबामीराततः केरलस्य कोल्लम इत्यत्र प्राप्तवन्तः आसन्। केरल प्रशासनेन एतद् रोगं निध्याय अवधानतापरा सूचना प्रख्यापिता। संक्रमित व्यक्तेः स्थितिः अधुना स्थिरा अस्ति। तस्य संपर्के समागतानां जनानाम् अपि सूचना अधिगता अस्ति। अस्मिन्नेव क्रमे केन्द्रीय स्वास्थ्य परिवार कल्याण मन्त्रालयः गुरुवासरे केरलस्य कोल्लम जनपदे मंकी पॉक्स रोगस्य प्रकरणानि दृष्टिपथं समागते सति सार्वजनिकोपायान् स्थापयितुं राज्य स्वास्थ्य अधिकारिभिः साकं सहयोगार्थम् एकम् उच्चस्तरीयं दलं केरलं प्रति प्रैषयत्। दलेऽस्मिन् राष्ट्रीय रोग नियन्त्रक केन्द्रं राममनोहर लोहिया चिकित्सालयस्य चिकित्सकाः विशेषज्ञाश्च समेत्य स्वास्थ्य परिवार कल्याण मन्त्रालयस्य वरिष्ठाधिकारिणः सम्मिलिताः सन्ति। अपरतः केन्द्र प्रशासनं मंकी पॉक्स रोगं सम्मुखीकर्तुं राज्येभ्यः केन्द्र शासित प्रदेशेभ्यश्च पत्रं विलिख्य स्वास्थ्य मन्त्रालयस्य दिङ्निर्देशानाम् अनुपालनाय अध्यर्थयत्। स्वास्थ्य मन्त्रालयस्य सचिवः राजेश भूषणः प्रत्यपादयत् यत् मंकी पॉक्स रोगः अशेषे हि विश्वे प्रसरति। भारते अपि जनस्वास्थ्यतन्त्रं सशक्ति भवेत् अथ च रोगात् विमोचनाय पूर्वयोजना निर्मातव्या अस्ति। केन्द्र प्रशासनं चिकित्सालयान्, चिकित्सकान्, रोगनिदान केन्द्राणि समेत्य सर्वेभ्यः सम्बद्धपक्षेभ्यः नियमितरूपेण मंकी पॉक्स रोगस्य नियन्त्रणाय प्रत्येकस्मिन् स्तरे कार्यं विधातुम् उक्तवत् अस्ति। अन्वीक्षणदलान्यपि सर्वेषु मार्गेषु संदिग्धरोगिणाम् अभिज्ञानाय परीक्षणाय च उक्तानि सन्ति। गुजरात राज्ये अतिवृष्ट्या नैकेषु जनपदेषु जलाप्लावन स्थितिः संवृत्ता। अनेन हि नैकत्र जनजीवनं प्रभावितम्। राज्ये अस्य मासस्य 10 दिनाङ्कात् अनवरतं 5मे दिवसे जलाप्लावन सदृशी स्थितिः दरीदृश्यते। एतत् कारणेन केचन राष्ट्रीय राजमार्गाः अपि पिनद्धाः, यद्धि अचिरमेव समुद्घाटयिष्यन्ते। अनेन कारणेन राज्ये साम्प्रतं यावत् 43 जनाः मृत्युमुपेताः। 44,000 प्रायाः जनाः सुरक्षितस्थानेषु प्रापिताः। साहाय्योद्धारकार्येषु राज्यापत्मोचनबलस्य, राष्ट्रियापत्मोचनबलस्य आहत्य 29 दलानि सन्नद्धानि सन्ति। अस्मिन्नेव क्रमे गुजरातस्य मुख्यमन्त्री भूपेन्द्र पटेलः अतिवृष्टिप्रभावितक्षेत्राणां स्थितिषु अनवरतं दृष्टिं स्थापयन्नस्ति। ह्यः रात्रौ असौ राज्यनियन्त्रणकेन्द्रं सम्प्राप्य सम्बद्ध जनपद अधिकारिभ्यः सूचनाम् अधिगतवान्। साहाय्योद्धारकार्याणां च स्थितिः तेन अवलोकिता। महाराष्ट्रस्य नैकेषु भागेषु अतिवृष्ट्या जनजीवनम् अस्तव्यस्तायितम्। विगतेभ्यः कतिपयदिवसेभ्यः राज्ये भीषणसनचेतना प्रसार्यते। अतिवृष्ट्या नैकाः नद्यः संकटचिह्नम् अतिक्राम्य प्रवहन्ते। एतन्निध्याय प्रशासनं नदीं परितः निवसन्तः जनान् व्यमोचयत्। प्रशासनं कारणं विनैव गृहात् निर्गन्तुं प्रत्याख्यापयत्। I2U2 इति भारत, इस्राएल, अमेरिका, संयुक्तारबामीरात चेति देशानां समूहस्य ह्यः प्रथमे उपवेशने प्रधानमन्त्री नरेन्द्र मोदी सम्मिलितः अभवत्। अस्मिन् उपवेशने अमेरिका देशस्य राष्ट्रपतिः जोसेफ आर बाइडेन, इस्राएल देशस्य प्रधानमन्त्री यायिर लैपिड,
अपि च संयुक्तारबामीरातस्य राष्ट्रपतिः शेख मोहम्मद बिन जायद अल नह्यानः अपि भागं गृहीतवन्तः। सम्मेलनं सम्बोधयता प्रधानमन्त्रिणा उक्तं यत् I2U2 इत्यस्य नेतारः जल, ऊर्जा, परिवहन, अंतरिक्ष, स्वास्थ्य, खाद्य सुरक्षा चेत्यादिषु षड् महत्वपूर्ण क्षेत्रेषु संयुक्त निवेश वर्धनाय सहमतिम् अभिव्यक्तवन्तः। इस पहली समिट में से ही I2U2 ने एक सकारात्मक एजेंडा स्थापित कर लिया है। हमने कई क्षेत्रों में जॉइंट प्रोजेक्ट्स की पहचान की है और उनमें आगे बढ़ने का रोडमैप भी बनाया है। I2U2 फ्रेमवर्क के तहत हम जल, ऊर्जा, परिवहन, स्पेस, स्वास्थ्य और खाद्य सुरक्षा के 6 महत्वपूर्ण क्षेत्रों में जॉइंट इन्वेस्टमेंट बढ़ाने के लिए सहमत हुए हैं। यह स्पष्ट है कि I2U2 का विजन और एजेंडा प्रोग्रेसिव और प्रैक्टिकल है। अपने देश की परस्पर स्ट्रेंथ्स, कैपिटल, एक्सपर्टाइज और मार्केट्स को मोबिलाइज करके हम अपने एजेंडा को गति दे सकते हैं और वैश्विक अर्थव्यवस्था में महत्वपूर्ण योगदान दे सकते हैं। प्रधानमंत्री नरेंद्र मोदी उक्तवान् यत् वर्धित वैश्विक अनिश्चिततायाः मध्ये अस्माकं सहकारी संरचना अपि व्यावहारिक सहयोगस्य उत्तमोदाहरणम् अस्ति। प्रधानमन्त्रिणा नरेंद्र मोदिना उक्तं यत् अस्मिन् प्रथमे शिखर सम्मेलने I2U2 इत्यनेन एका सकारात्मिका कार्यसूचिः स्थापिता, विभिन्न क्षेत्रेषु संयुक्त परियोजनानाम् अभिज्ञानं कृतम्, अथ अग्रे वर्धनाय च एकस्याः कार्यप्रणाल्याः निर्माणमपि कृतम्। राष्ट्रीय जनतांत्रिक संयुतेः राष्ट्रपति पदस्य प्रत्याशिन्याः द्रौपदी मुर्मू वर्यायाः मुम्बय्यां स्वागतं विहितम्। तस्याः स्वागताय आदिवासी स्थलेभ्यः आगताभिः आदिवासिभिः विशेष नृत्य प्रस्तुतिः प्रस्तुता। महाराष्ट्रस्य पालघर, मोखाडा, जवाहर चेति जनपदेभ्यः आगताभिः आदिवासिभिः द्रौपदी वर्यायाः स्वागताय स्वीय आदिवासी नृत्य शैल्याः उत्कृष्टं प्रदर्शनं प्रस्तुतम्। अस्मिन्नवसरे महाराष्ट्रस्य मुख्यमंत्री एकनाथ शिंदेः, उपमुख्यमंत्री देवेंद्र फडणवीसः, केंद्रीय मंत्री पीयूष गोयलः, नितिन गडकरी, रामदास आठवले, नारायण राणे, महाराष्ट्रस्य भाजपा दलस्य प्रदेशाध्यक्षः चंद्रकांत पाटिलः, भाजपा महासचिवः विनोद तावडे इत्यादयः नेतारः उपस्थिताः आसन्। ब्रिटेन देशीयः पूर्व वित्त मंत्री ऋषि सुनकः कंजर्वेटिव दलस्य नेतृरूपेण प्रधानमन्त्रीरूपेण चयनाय च मतदानस्य द्वितीयं चरणमपि विजितवान्। द्वितीय चरणे असौ 1,100 मतानि समधिगतवत्। अपरतः उपव्यापार मंत्री पेनी मोर्डंट 63, अथ च विदेश मंत्री लिज ट्रूस 64 मतानि अधिगतवती। द्वितीय चरणात्मके मतदानक्रमे अटॉर्नी जनरल सुएला ब्रे-वर्मन प्रधानमंत्री पद प्रत्याशिनां क्रमात् बहिर्भूता। चरणद्वये शीर्षस्थानं भजमानः भारतीय मूलस्य सांसद ऋषि सुनकः इतोपि सुदृढ़ स्थितौ वर्तते। तृतीय चरणात्मकं मतदानं सोमवासरे अनुष्ठास्यते। अन्तिम परिणामः सितंबर मासस्य 5मे दिवसे घोषयिष्यते। भारत इंग्लैंडयोर् मध्ये स्पर्धमानायाम् एकदिवसीय स्पर्धा श्रृंखलायां ह्यः इंग्लैंड दलेन भारतं 100 धावनाङ्कैः पराजितम्। अनेन सहैव तिसृणाम् एकदिवसीय स्पर्धा श्रृंखलायाम् उभे दले एकेन अंकेन समत्वं भजेते। इंग्लैंड दलं प्रथमं क्रीडत् 46+200 धावनाङ्कान् समधिगतवत्। प्रत्युत्तरे भारतं 46+100 धावनाङ्कान् एव समधिगतवत्। इंग्लैंड दलस्य प्रमुख कन्दुकक्षेपकः 6 भारतीय क्रीडकान् क्रीडातो बहिष्कृतवान्। निर्णायिकी स्पर्धा रविवासरे क्रीडिष्यते। एतत् वार्ता संस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। भूयात् तावत् मङ्गलम्। होंगे बच्चे